ध्रुवं शिवेन सह मोदते इति देव्याः कवचं सम्पूर्णम्। ऋग्वेदोक्तं देवी सूक्तम् अहमित्यर्थस्य सूक्तस्य वागाम्भृणी ऋषिः सच्चित्सुखात्मकः सर्वगतः परमात्मा देवता द्वितीयाया ऋचो जगति शिष्टानां दृष्टुच्छन्दः देवी माहात्म्यपाठे विनियोगः ध्यादम् सिंहस्ता शशिशेखरामरगतप्रत्यैश्चतुर्भिर्भुजैः शङ्खं चक्रधनुश्शरांश्च ददधि नेत्रैस्त्रिभिः शोभिता आमुक्ताङ्गदहारकङ्कणरणकाञ्चीरणन्नूपुरा दुर्गा दुर्गतिहारिणी भवतु नो रत्नोल्लसत्कुण्डला। ॐ अहं रुद्रेभिर्वसुभिश्चराम्यहमादित्यैरुतविश्वदेवैः अहं मित्रावरुणोभाभिभर्म्यहमिन्द्राग्नि अहमश्विनोभा अहं सोममागनसं बिभर्म्यहं त्वष्टारमुदभूषणं भगम् अहं ददामिन्द्रवीदं अविष्माते सुप्राव्ये यजमानाय सुन्वते अहं राष्ट्री सङ्गमदीपसूनां चिकितुषी प्रथमा विज्ञानां तां महादेवाभ्यददुः रुद्रा भूरिस्तात्रा भूया वेशयन्ती मया सो अन्नमद्दिजो विपश्यति यप्राणिधियैः शृणोत्युक्तम् अमन्तभोपां तमुपक्षीयन्ति श्रुतिश्रुतश्रद्धिवन्ते वदामि अहमेव स्वजमिदं वदामि जुष्टं देवेभिरुतमानुषेभिः यं कामयेतं तमुग्रं कृणोमि तं ब्रह्माणं तमर्षिं तं सोमेधाम् अहं रुद्राय धनुरातनोमि ब्रह्मद्विशेषरवेहन्तबावो अहं जनाय समदं कृणोम्यहं द्यावा पृथिवी आविवेश अहं सूवे पितरमस्य मूर्धं मम योनिरप्स्वान्तः समुद्रे ततो विदिष्टे भुवनानुविश्वोतामोऽद्यां भस्मनोपस्पृशामि अहमेव भात इव प्रभाभ्यरभमाना भुवनानि विश्वा परो दिवा परेण पृथिव्यै तावती महिना संबभूव। यार ये अडल्टिंग ना, रोज वही अलार्म, वही ट्रैफिक, वही आवर लॉन्ग क्विक कॉल्स। अब तो फ्राइडे भी मंडे जैसा लगने लगा है। बट जब से आई फाउंड Spotify डे लिस्ट, माय वाइब स्टेज फ्रेश एवरी सिंगल डे। लाइक टुडे इट्स गोइंग टू बी 90s teen rock and Monday morning. Okay, now that's something. Have you tried D-List? It's your day in a playlist. Search yours now. अथ अष्टमोऽध्यायः ध्यानम्। अरुणां करुणातरङ्गिताक्षी धृतपाशान्कुशपाणचापहस्ताम् अणिमादिविरावृतां मयूखैः अहमित्येव विभावये भवानी। ॐ ऋषिरुवाच चण्डे च निहते दैत्ये मुण्डे च विनिपातिते बहुलेषु च सैन्येषु क्षयितेष्वसुरेश्वरः ततः कोपपराधीनचेता शुम्भप्रतापवान् उद्योगं सर्वसैन्यानां दैत्यानामादिदेशः अद्य सर्वबलैर्दैत्याः षडशीतिरुदायुधाः कम्बूनां चतुरशीतिर्निर्